नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। मलेशिया राष्ट्रे सबा नदीकूले अतिशक्तं भूचलनम् अजायत। बोर्नियो द्वीपसमूहे सोमवारे प्रत्युषसि सञ्जाते भूकम्पे रिक्टर स्केल् 7.1 तीव्रता रेखाङ्किता इति ज्ञायते। मलेशिया प्रादेशिकसमये प्रत्युषसि एकहोरासमये एव भूगर्भात् 19,600.8 किलोमीटर् अगाधतले एव भूमर्दः अजायत। साधारणरीत्या 7.1 तीव्रयुक्तं भूचलनं बृहत् नष्टं जनयति। तथापि अत्र वर्धितप्रत्याघातः न दृष्टः आसीत्। सर्वकारः कूलदेशेषु जाग्रतानिर्देशं निरदिशत् च। नष्टस्य जीवहानेश्च विवरणं सर्वकारेण न बहिः आगतम्। मेक्सिको राष्ट्रे राजधान्यां मेक्सिको नगरे उन्मादकवस्तु नेतारं सैनिकनिर्णयद्वारा हत्वा मेक्सिको सर्वकारः एन् मेन्चो इति कुप्रसिद्ध नेता एव रक्षिपुरुष आक्रमणे हतः। तेन साकं 7 सङ्घाङ्गाश्च हताः आसन्। मेक्सिको राज्यस्य जालियो इति पश्चिमनगरे एव सैनिकनिर्णयः अजायत। 61 वयस्कः एल् मेन्चो समीपकाले एव क्रूरकर्मणि व्यापृतः आसीत्। जालिगो जनरेशन् कार्टल् इति अधोलोक नेतृत्वे स्वयम् अवरोधितः सः जनान् सर्वकारं च विभीषयित्वा निर्बाधम् उन्मादकवस्तूनां क्रयविक्रये व्यापृतः आसीत्। आक्रमप्रत्याक्रमणे एकः रक्षिपुरुषः हतः, 3 मारिताश्च। अमेरिकाराष्ट्रेण कृतसन्देशस्य पश्चात्तले एव अस्य हत्या इति अमेरिका सैनिकनेतृत्वं न्यवेदयत्। हत्यायाः परम् अस्य स्वाधीनमेखलासु बृहत् सङ्घर्षाणि अजायन्त च। मेक्सिको नगरमभिभाव्य इतर लाटिन् अमेरिका राष्ट्रेषु अपि सङ्घर्षावस्थाः वर्तन्ते इति सर्वकारः न्यवेदयत्। बहूनि यात्राविमानानि प्रवर्तनानि स्थगितानि सन्ति। हत्यायाः पूर्वं तं निगृह्यमानं सर्वकारसङ्घं प्रति अमेरिकाराष्ट्रं $15 मिलियन् पारितोषेण प्रख्यापयति स्म। धन्यवादः।